भावः यः भूधातोः लुटि लकारे प्रथम पुरुषैकवचने भविता इति रूपं साधितम्। तत्र गुणप्राप्तेः तन्निषेधस्य च चर्चा अवशिष्टा अस्ति, सा इदानीं विधीयते। प्रथमं पुनः एकवारं प्रक्रिया स्मरणीया। भूधातोः लुटि लकारे प्रथम पुरुषैकवचने तिबादेशे भू ति इति स्थितौ तिपः सार्वधातुक संज्ञायां कर्तरि शप इति शपि प्राप्ते तं बाधित्वा स्यतासि लृलुटोः इति सूत्रेण लुटि लकारे तासि प्रत्ययो विधीयते। तासि प्रत्यये कृते भू तास् ति इति रूपं संजातम्। तासः आर्धधातुकं शेषः इति आर्धधातुक संज्ञा भवति। स च वलादिः अस्ति, अतः आर्धधातुक शेड् वलादेः इति सूत्रेण तासः इडागमो भवति, टित्वात् आदिर्भवति, ततश्च रूपं जातं भू ईतास्ति। भूधातोः इगन्तस्य अंगस्य सार्वधातुकार्धधातुकयोः इति सूत्रेण आर्धधातुके तासि प्रत्यये परे गुणो भवति ऊकारस्य ओकारः, अतस्य ओकारस्य अचि परे अवादेशो भवति। एवं च भवितास्ति इति रूपं जातम्। भवितास् इति रूपं तु लुटि लकारे सर्वेषु प्रत्ययेषु अस्माभिः संसाधनीयं भविष्यति। अत्र प्रथम पुरुषैकवचने तिपः स्थाने लुटः प्रथमस्य डारुरसः इति सूत्रेण अस्माभिः डा इति आदेशो विहितः। स च अनेकाल्त्वात् सर्वादेशः भवति। कथम अनेकाल कथम सर्वादेशः इति सर्वम् उक्तं यः पाठे। तिपः स्थाने डा इति सर्वादेशे कृते तत्र आदेशानन्तरं प्रत्ययादित्वात् डकारस्य चुटु इति संज्ञायां लोपे आ इति शिष्यते, तर्हि रूपं जातं भवितास् आ। डा प्रत्ययः डित अस्ति, डितः प्रयोजनं डित्वस्य प्रयोजनं टेः इति सूत्रेण टे लोपः एव वर्तते, अन्यत् प्रयोजनं किमपि नास्ति अत्र। अतः डित्व सामर्थ्यात् यद्यपि भवितास् इत्यस्य भ संज्ञा नास्ति, तथापि भत्वा भावेपि डित्व सामर्थ्यात् टेर् लोपो भवति। टिः अस्ति, तास् इत्यत्र आस् इति शब्दः। तासः टेः आसः लोपे कृते सति रूपं शिष्यते भवित् अग्रे आ। भवित आ इत्यस्यां दशायां गुणः प्राप्नोति। केन सूत्रेण गुणः प्राप्नोति? तत् सूत्रं निर्दिशति ग्रंथकारः पुगंत लघु पदस्य च। कः अर्थः अस्य सूत्रस्य? सूत्रे द्वे पदे स्तः पुगंत लघु पदस्य इति समस्तम् एकं पदं षष्ठी एकवचनान्तं च इति अव्ययम्। तत्र समास विग्रहो विधेयः। पुगंत लघु पदस्य इत्यत्र
बहुव्रीहि गर्भो द्वंद्वो वर्तते। प्रथमम उगंत पदे बहुव्रीहि एवं लघुपद पदे बहुव्रीहि ततः तयोः पदयोः समाहार द्वंद्वो वर्तते। क्रियतां विग्रहः प्रथमं पुगंत इत्यस्य विग्रहः पुक् अन्तः यस्य तत् पुगन्तम् एवं लघुपदम् इत्यस्य विग्रहः लघ्वी उपधा यस्य तत् लघुपदम्। इदानीम् अनयोः पदयोः द्वन्द्वः क्रियते। पुगन्तं च लघुपदं च तयोः समाहारः पुगन्त लघुपदम् तस्य पुगन्त लघुपदस्य। एवं समास विग्रहाः सन्ति। अंगस्य इत्यस्य अधिकारो वर्तते अतः अंगस्य इति पदस्य अनुवृत्तिर्भवति। पुगन्तस्य लघुपदस्य च अंगस्य एवं अन्वयः क्रियते। अंगस्य इति विशेष्यं पुगन्तस्य लघुपदस्य इति द्वे अपि तस्य विशेषणे। पुगन्तं यत् अंगं लघुपदं च यत् अंगं तस्य अंगस्य। अग्रे इको गुण वृद्धि इति परिभाषया षष्ठ्यन्तम् इकः इति पदम् अत्र उपतिष्ठते। अंगस्य इति या षष्ठी सा अवयव षष्ठी, इकः इत्यत्र या षष्ठी सा स्थान षष्ठी। अतः अर्थो भविष्यति अंगावयवस्य इकः स्थाने। पुगन्तं यत् अंगं लघुपदं च यत् अंगं तस्य अंगस्य अवयवः यः इक् तस्य इकः स्थाने। इकः स्थाने किं भवति? मिदेर् गुणः इति सूत्रात् अत्र गुणः इति पदम् अनुवर्तते अतः इकः स्थाने गुणो भवति। कुत्र भवति? सार्वधातुकार्धधातुकयोः इति सूत्रम् अनुवर्तते अतः सार्वधातुकार्धधातुकयोः प्रत्यययोः परयोः सतोः भवति। अवगम्यते? सार्वधातुके प्रत्यये परे आर्धधातुके च प्रत्यये परे पुगन्तं यत् अंगं लघुपदं च यत् अंगं तस्य अंगस्य अवयवः यः इक् तस्य इकः स्थाने गुणो भवति इति सूत्रस्य अर्थः निष्पन्नः। तदेव वृत्तौ उक्तम् पुगन्तस्य लघुपदस्य च अंगस्य इको गुणः स्यात् सार्वधातुकार्धधातुकयोः इति। अनेन सूत्रेण भवित् आ इत्यस्यां दशायां गुणः प्राप्नोति। कथं? सूत्रं घटयतु। आ इति प्रत्ययः आर्धधातुकसंज्ञकः सार्वधातुकसंज्ञकः। आ इति प्रत्ययः सार्वधातुकसंज्ञकः अस्ति। तिंशित् सार्वधातुकम् इति तिपः सार्वधातुकसंज्ञा तस्य आदेशः डा प्रत्ययः सोऽपि स्थानिवत्वात् सार्वधातुकसंज्ञकः। तो सार्वधातुकसंज्ञकः प्रत्ययः अस्ति आ। तस्मिन् प्रत्यये परे अंगं वर्तते भवित्। भवित् इति अंगं वर्तते। कीदृशम् अंगं? लघुपदम्। लघ्वी उपधा यस्य तत् लघुपदम्। भवित् इत्यस्य अंगस्य उपधा कः? उपधा भवति अन्त्यात् अलः पूर्वो वर्णः। भवित् इत्यत्र अन्त्यः अल् वर्तते तकारः तस्मात् पूर्वः वर्णः इकारः। सः इकारः उपधा वर्तते। स च इकारः लघुः अस्ति। अतः लघ्वी
या उपधा इकारः यस्य कस्य भवित इत्यस्य अंगस्य। भवित इति अंगम लघुपदम अस्ति, तस्मात् परः प्रत्ययः वर्तते आ इति सार्वधातुक संज्ञकः। अतः तस्मिन् प्रत्यये परे भवित इत्यस्य अंगस्य लघुपदस्य तदवयवस्य इकः इकारस्य गुणः प्राप्नोति। सूत्रार्थः संगतः भविता इत्यत्र उदाहरणे अस्य सूत्रस्य संगतिः जाता। सार्वधातुके आ इति प्रत्यये परे यत् लघुपदम अंगम भवित इति तस्य अवयवः यः इक इकारः तस्य इकारस्य स्थाने गुणः प्राप्नोति। स गुणो न भवति। कुतो न भवति अग्रे उच्यते। मध्ये पंक्तिः अस्ति, तस्य व्याख्यानं पश्चात् करिष्यामः। गुण निषेधाय सूत्रम् अस्ति दीधिवेवीटाम्। एक पदम इदं सूत्रम्, दीधिवेवीटाम् इति एकमेव पदम्। दीधिश्च वेवीश्च इट् च इति दीधिवेवीटः। वेवी इत्यस्य अन्त्येन ईकारेण सह इटः इकारस्य सवर्ण दीर्घः। अतः दीधिवेवीटः इति प्रथमा बहुवचने रूपम्, तेषां षष्ठी बहुवचने रूपम् दीधिवेवीटाम्। अर्थात दीधि इति धातोः वेवी इति धातोः इटः इडागमस्य, इट् शब्देन अत्र इडागमो गृह्यते। इडागमस्य च यः इकारः तस्य इकारस्य गुणो न भवति। अयम् अर्थः। दीधिवेवीटाम् इति सूत्रस्य अर्थः दीधिवेव्योः इटश्च गुणवृद्धि नास्तः। इको गुणवृद्धि इति सूत्रात् गुणवृद्धि इति पदम् अनुवर्तते। तेन गुणवृद्धि इति पदानुवृत्त्या अस्य सूत्रस्य अर्थो भवति दीधिवेभ्योः इटश्च गुणवृद्धि नस्तः। न इति पदम् अपि अनुवर्तते। न धातुलोप आर्ध धातुके इति सूत्रात्। द्वयोः पदयोः अनुवृत्तिरस्ति। इको गुणवृद्धि इति सूत्रात् गुणवृद्धि इति पदस्य न धातुलोप आर्ध धातुके इति सूत्रात् न इति पदस्य एकं पदम् इदं सूत्रम् एक पद रूपं वर्तते। अतः सूत्रस्य अर्थो जातः दीधिवेव्योः धात्वोः इटश्च आगमस्य गुणवृद्धि नास्तः। न गुणो भवति नापि वृद्धिर्भवति। यत्र गुणः प्राप्नोति तत्र गुणस्य निषेधः, यत्र वृद्धिः प्राप्ता अस्ति तत्र वृद्धेरपि निषेधो भवति अनेन सूत्रेण। अत्र प्रकृते उदाहरणे भवित आ इत्यत्र इट् आगमः वर्तते। भवित इत्यत्र तासेः इडागमः अस्ति। तस्य इडागमस्य इडागम रूपस्य इकारस्य स्थाने प्राप्तो यः गुणः तस्य गुणस्य निषेधः अनेन क्रियते। यतो हि इकारः इट् वर्तते, आगमः वर्तते, अतः तस्य इकारस्य स्थाने गुणो न भवति। दीधिवेवीटाम् इति सूत्रेण गुण निषेधे सति भवित आ इत्येवम् एव रूपं तिष्ठति। वर्ण सम्मेलने भविता इति रूपं सिद्धं भवति। रूपं साधितम्। इदानीम् अत्र पुगन्त लघुपदस्य च इति सूत्रे पंक्तिः वर्तते। तस्याः पंक्तेः व्याख्यानम् अपेक्षितम् अस्ति। पंक्तिरस्ति येन न व्यवधानं तेन व्यवहितेपि वचन प्रामाण्यात् तेन भिन्नति इत्यादौ अनेक व्यवहितस्य इको
न गुणः। अत्र भविता इति उदाहरणे भवद्भिः प्रश्नो विधेयः यद् भवित आ इत्यस्यां दशायां पुगन्त लघु पदस्य च इति सूत्रेण गुणः प्राप्तो भवति इति यदुक्तं तत् कथं संभवितुम् अर्हति। अत्र गुणः कथं प्राप्नोति, यतो हि सार्वधातुकार्धधातुकयोः गुणो भवति इति उक्तं। निमित्तम् अस्ति सार्वधातुकम् आर्धधातुकं च। कस्य स्थाने गुणो भवति, इकः स्थाने, अंगावयवस्य इकः गुणो भवति। स्थानी वर्तते इक्, निमित्तं वर्तते सार्वधातुकं वा आर्धधातुकं वा। तयोः स्थानी निमित्तयोः परस्परम् अव्यवधानम् अपेक्षितम्। यतो हि सार्वधातुकार्धधातुकयोः इत्यत्र सप्तमी विभक्तिरस्ति। सप्तमी निर्दिष्टं कार्यं वर्णान्तरेण अव्यवहितस्य पूर्वस्य भवति। तस्मिन्निति निर्दिष्टे पूर्वस्य इति परिभाषया, यथा इको यणचि। अत्र अजव्यवहित पूर्वस्य इकः स्थाने यण् इत्यर्थः। तेन सुधि उपास्यः इत्यत्र अच् उपास्यः इति शब्दे उकारः। तदव्यवहित पूर्वः इक् धी इत्यत्र धकारोत्तरवर्ती ईकारः, तस्य यण् भवति, न तु सकारोत्तरवर्तिनः उकारस्य स्थाने भवति। सकारोत्तरवर्ती उकारः अपि इक् अस्ति, परन्तु तस्य इकः स्थाने यण् न भवति। कस्मान्न भवति, यतो हि सः इक् अजव्यवहित पूर्ववर्ती नास्ति। यदि सकारोत्तरः उकारः इक् तर्हि अच् कः, धकारोत्तरः ईकारः। तो यह अच् धकारोत्तरः ईकारः, तस्य पूर्ववर्ती तु वर्तते उकारः, परन्तु अव्यवहित पूर्ववर्ती न वर्तते, यतो हि मध्ये धकारः व्यवधानम् अस्ति। अतः तस्य उकारस्य यण् न भवति। कस्मान् न भवति, धकारेण व्यवधानात्। तथैव अत्रापि सार्वधातुकार्धधातुकयोः इति सप्तमी अस्ति। अतः सार्वधातुकार्धधातुका व्यवहित पूर्वस्य इकः स्थाने गुणः इत्यर्थः करणीयः। अत्र सार्वधातुकम् अस्ति आ इति प्रत्ययः, तदव्यवहित पूर्वः इक् इकारः भवित् इत्यत्र नास्ति, अपितु इकारस्य आकारस्य च प्रत्ययस्य मध्ये व्यवधानं वर्तते तकारः। तकार व्यवधाने सति इकारस्य स्थाने गुणः कथं प्राप्नोति, गुणः अत्र प्राप्तः एव न इति प्रश्नः कर्तुं शक्यते भवद्भिः। भवतां पक्षतः अयं प्रश्नः। तस्य प्रश्नस्य समाधानं कृतम् अत्र ग्रन्थकारेण स्वयं। कृपालुना ग्रन्थकृता शिष्य हृदि निहितं प्रश्नम् आदाय समाधानम् उपस्थापितम्। किं समाधानम् अस्ति, येन नाव्यवधानं तेन व्यवहितेऽपि भवति कार्यम्। नाव्यवधानम् इत्यत्र द्वौ नयौ स्तः। न इति एकः नय, अव्यवधानम् इत्यत्र अ इति शब्दः द्वितीयः नय। न व्यवधानम् अव्यवधानम्। नय द्वयं भवति प्रकृतार्थ दार्ढ्याय। प्रकृतम् अर्थं दृढयितुं नय द्वय प्रयोगः क्रियते। न पठति इति न अर्थात अवश्यं पठति। एवमेव येन न अव्यवधानम् इत्यस्य अर्थः
यत् कर्तृकम् व्यवधानम् आवश्यकम् अपरिहार्यम्। यत् कर्तृकम् व्यवधानम् अनिवार्यम्। व्यवधानेन बिना यत्र कार्यं भवितुं नार्हति, तेन व्यवधानेपि कार्यं भवति। येन नाव्यवधानम् अर्थात यत् कर्तृकम् व्यवधानम् अपरिहार्यम् अनिवार्यम् अवर्जनीयम् आवश्यकम्। अत्र एकस्य वर्णस्य व्यवधानं तु आवश्यकम्, यतोहि शास्त्रं वदति सार्वधातुके आर्धधातुके परे पुगन्तस्य लघुपधस्य च अंगस्य अवयवः यः इक् तस्य गुणो भवति। अत्र इकः सार्वधातुकार्धधातुकयोर्मध्ये एकस्य वर्णस्य व्यवधानं तु आवश्यकम्। व्यवधानं विना न भवेत् लघुपदम् अंगम न वा भवेत् पुगन्तम् अंगम। यथा उदाहरणेन ज्ञातव्यम्। प्रथमं पुगन्तस्य अंगस्य उदाहरणं ग्राह्यम्। रडि धातोः णिचि प्रत्यये परे सति पुगागमो भवति। अर्थे ह्री भी रि क्नुयि क्ष्माय्यातां पुङ्डौ इति सूत्रेण णिचि परे अर्थ्यादीनां धातूनां पुक् भवति। रडि धातोः णिचि परे धातोः पुकी आगमे तत्र अनुबंध लोपे पकारे पकारे अवशिष्टे किम रूपं भवति? रडि प इ। रडि प इ इत्यत्र पुगन्तम् अंगम् अस्ति रडिप्। प्रत्ययः परः अस्ति णिच्। णिचि प्रत्यये परे यत् पुगन्तम् अंगम रडिप् इति तस्य अवयवः यः इक् रडिकारः तस्य गुणो भवति। अनेन सूत्रेण रडिकारस्य गुणे रप्रत्वे अर्प इ सम्मेलने अर्पि इति धातुः ण्यन्तो जायते, तस्मात् लटि अर्पयति इति रूपं सिद्ध्यति। अत्र प्रत्ययस्य इकः ऋकारस्य च मध्ये व्यवधानम् अस्ति न वा? व्यवधानम् अस्ति। कः? पकारः। यदि पकार व्यवधानं न स्यात् तर्हि प्रत्यये परे पुगन्तम् अंगम स्यात्। सार्वधातुके आर्धधातुके प्रत्यये परे गुणो भवति कस्य? पुगन्तस्य अंगस्य। पुगन्तम् अंगम किम? ऋ प इति। यदि तत्र पकारः पुगागमः न स्यात् तर्हि तु ऋ इ इत्येव रूपं स्यात्। तदा प्रत्यये परे पुगन्तम् अंगम एव न भवेत्। पुगन्ताङ्गाभावे कथम् अनेन सूत्रेण गुणः स्यात्? अतः अनेन सूत्रेण गुणप्रवृत्त्यर्थं पुगन्तत्व सिद्ध्यर्थं तत्र पुक् रूपस्य पकारस्य व्यवधानम् आवश्यकम् अनिवार्यम् अस्ति। बिना पकार व्यवधाने पुगन्तम् अंगम न भवति। अपुगन्तस्य अंगस्य अभावे तदवयवस्य इकः गुणं कथं भवितुम् अर्हति? तथैव लघुपद विषयेपि लघुपदम् अंगम अस्ति। इदमेव उदाहरणं गृह्यतां भवित्। भवित् इति लघुपदम् अंगम कदा भवति? यदा इकारस्य प्रत्ययस्य च मध्ये तकारः व्यवधानं भवति तदैव। यदि अत्र तकारः न स्यात् तर्हि किं रूपं स्यात्? भवि आ। अत्र प्रत्यये परे लघुपदम् अंगम अस्ति। भवि इति लघुपदम् अस्ति नहीं। उपधा कः भवति? अन्त्यात् अलः पूर्वो वर्णः। भवि इत्यत्र इकारः उपधा नास्ति, अन्त्यः वर्णः अस्ति। तस्मात् पूर्वः वकारः अस्ति, स उपधा भविष्यति। भवित् इति यदा गृह्यते तदा भवित् इति लघुपदम् अंगम अस्ति। यतोहि अत्र अन्त्यः वर्णः तकारः, तस्मात् पूर्ववर्ती वर्णः इकारः। सः उपधा संज्ञकः,
स च लघुः वर्तते अतः भवित इति भवति लघुपदम अंगम तस्य अंगस्य अवयवः इक वर्तते इकारः तस्य इकारस्य गुणो भवति तकार व्यवधानं विना सूत्रं प्रवर्तितुं न शक्नोति यदि तकार व्यवधानं नास्ति भवि आ इति अस्ति तर्हि पुगन्त लघुपदस्य च इति सूत्रस्य प्रवृत्तिः कथं भविष्यति तत्र लघुपदम अंगम एव न प्राप्येत अतः एतस्य सूत्रस्य प्रवृत्त्यर्थम् इकः सार्वधातुकार्धधातुकयोः प्रत्यययोः मध्ये एकस्य पुगन्तस्थले पकारस्य अन्यस्थले अन्यस्य कस्यचित् लघुपदस्थले अन्यस्य कस्यचित् हलः वर्णस्य व्यवधानम् आवश्यकम् अनिवार्यम् अस्ति अतः येन नाव्यवधानम् अर्थात यत् कर्तृकम् व्यवधानम् आवश्यकम् अपरिहार्यम् तेन व्यवहितेपि तेन व्यवधानेपि भवति कार्यम् इति सिद्धान्तः वर्तते अन्यथा सूत्रं व्यर्थं स्यात् यदि व्यवधानो व्यवधानं न गृह्येत तर्हि सूत्रस्य प्रवृत्तिरेव क्वचित् न स्यात् सूत्रस्य उदाहरणम् एव किमपि न लभ्येत तदा सूत्रम् एव व्यर्थं स्यात् सूत्रस्य प्रवृत्ति विषयता एव न लभ्येत अतः वर्ण व्यवधाने एक वर्ण व्यवधाने यतो हि एकस्य वर्णस्य व्यवधानम् आवश्यकम् एकाधिक वर्ण व्यवधाने न प्रवर्तते यतो हि एकाधिकानां वर्णानां व्यवधानम् आवश्यकं नास्ति एकस्य वर्णस्य व्यवधानम् आवश्यकम् अस्ति पुगन्तत्व सिद्धयेपि लघुपदत्व सिद्धयेपि अतः एक वर्ण व्यवधाने इदं सूत्रं प्रवर्तते तेन भवित आ इत्यत्र तकार व्यवधाने अस्य सूत्रस्य प्राप्तिरस्ति तस्याः प्राप्तेः निषेधः दिधिवेविकाम् इति सूत्रेण अत्र क्रियते अन्यत्र भवति यत्र लघुपदम् अंगम् अस्ति तस्मात् परं सार्वधातुकम् अर्धधातुकं वा प्रत्ययोस्ति तत्र एकस्य वर्णस्य व्यवधाने गुणो भवति यतो हि येन नाव्यवधानम् इत्युक्तम् तेन इदम् आयातं यत् यत् कर्तृकं व्यवधानम् अत्यावश्यकं तस्यैव वर्णस्य व्यवधाने कार्यं भवति ततोधिकानां वर्णानां व्यवधाने न भवति अतएव भिन्नति इत्यादौ अनेक व्यवहितस्य इको न गुणः कश्चित् पृच्छेत् भिन्नति अत्र भिनद ति इत्यस्यां दशायां सार्वधातुक प्रत्ययः वर्तते तिः तस्मिन् प्रत्यये परे लघुपदम् अंगम वर्तते भिनद भिनद इत्यत्र लघुः वर्तते उपधा दकारात् पूर्ववर्ती वर्णः अकारः सः लघुः वर्तते लघुपदम् अंगम अस्ति भिनद तस्य अवयवः अस्ति इक इकारः बकारोत्तरवर्ती इकारः तस्य इकारस्य गुणः स्यात् यथा भविता इत्यत्र गुणः प्राप्तः तथैव भिनद ति इत्यत्रापि ति शब्दे परे ति प्रत्यये परे यत् लघुपदम् अंगम भिनद तस्य अवयवः यः इक कः इकारः तस्य इकारस्य गुणः कथं न भवति तत्र गुणो भवेत् तत्र उच्यते अत्र एक वर्णस्य व्यवधानं नास्ति इकारस्य अप्रत्ययस्य च मध्ये नकार अकार दकाराणां त्रयाणां वर्णानां व्यवधानम् अस्ति एतेषां त्रयाणां वर्णानां व्यवधानं लघुपदत्व सिद्धये आवश्यकम् अपरिहार्यं नास्ति लघुपदत्व सिद्धये एकस्य वर्णस्य व्यवधानम् अपेक्षितं वर्तते अत्र तु अनेकेषां वर्णानां व्यवधानम् अस्ति अतः भिन्नति इत्यत्र गुणो न भवति
यत्र एकस्य वर्णस्य व्यवधानं केषां मध्ये स्थानिनः इकः निमित्तयोः सार्वधातुकार्धधातुकयोर्मध्ये तत्र भवति गुणः अनेन सूत्रेण यथा अर्पयति इत्यत्र भवति। पुगन्त लघुपदस्य च इत्यस्य लघुपद निमित्तक गुणस्य उदाहरणं बोधति। बुध धातोः लटिति शपि शपि परे लघुपदम अंगम बुध इति तत्र उकारस्य व्यवधानेपि इकः उकार धकारस्य व्यवधानेपि इकः उकारस्य स्थाने गुणो भवति। उकारस्य उकारे गुणे रूपम जायते बोधति शोचति नोदति एवमेव। तर्हि भविता इति रूपम शंका समाधान पूर्वकम साधितम। इदानीम अग्रे अन्यानि रूपाणि साधनीयानि। प्रथम पुरुषैक वचने भविता प्रथम पुरुष द्विवचने भवितास् इति रूपम तु सर्वत्र साधनीयम् एव। इवादिषु सर्वेषु प्रत्ययेषु शपं बाधित्वा तासि प्रत्यये तस्य इडागमे धातोः गुणे अवादेशे भवितास् इति रूपम् अस्ति। तत्र तिङ् प्रत्ययाः योजनीयाः तिवादयः योजनीयाः। तो प्रथम पुरुषैक वचने तिपि तिपः डादेशे भविता इति रूपं जातं। द्विवचने प्रथम पुरुष द्विवचने तसि प्रत्यये तसः स्थाने रौ इति आदेशो भवति। लुटः प्रथमस्य डा रौ रसः। एकवचनस्य स्थाने डा द्विवचनस्य स्थाने रौ बहुवचनस्य स्थाने रस एते आदेशाः भवन्ति। द्विवचनस्य तसः स्थाने रौ इति आदेशे कृते रूपं जायते भवितास् रौ। अत्र तासः सकारस्य लोपार्थं सूत्रम् उपदिशति। तासस्त्योर्लोपः तासेः अस्तेश्च लोपः स्यात् साधौ प्रत्यये परे। तासस्त्योर्लोपः इति सूत्रे पदद्वयं वर्तते। तासस्त्योः इति षष्ठी द्विवचनान्तं लोपः इति प्रथमैकवचनान्तं। तासस्त्योः इत्यत्र समासः वर्तते। ताश्च अस्तिश्च इति तासस्ति तयोः तासस्त्योः। अतएव अस्य पदस्य अर्थो जातः तासेः अस्तेश्च। लोपः सूत्रे लोपः इति पदं वर्तते। तासस्त्योर्लोपः तासेः अस्तेश्च लोपः स्यात्। कुत्र उच्यते साधौ प्रत्यये परे। अयम् अर्थः कथं लभ्यते इति विचारणीयम्। साधौ प्रत्यये परे सः स्यार्थ धातुके इति सूत्रमस्ति। तस्मात् सप्तम्यन्तं सि इति पदम् अनुवर्तते। सि स शब्दस्य सप्तम्येक वचने रूपं वर्तते सि। सि इत्यस्य अनुवृत्तिः जाता। अंगाधिकारे सूत्रं वर्तते। अंग शब्देन प्रत्ययस्य आक्षेपो भवति। कथं? यतो हि प्रत्यये परे एव अंग संज्ञा भवति। यस्मात् प्रत्यय विधिस् तदादि प्रत्ययेङ्गम्। तस्मिन् प्रत्यये परे यह प्रत्ययः यस्मात् क्रियते तस्मिन् प्रत्यये परे पूर्वस्य सः प्रकृतिभूतः शब्दः आदिः यस्य तत् तदादि तदादि अंगम भवति। प्रत्यये परे तदादि अंगम भवति। अंग संज्ञायां प्रत्ययस्य अपेक्षा वर्तते।
प्रत्ययं विना अंग संज्ञा न भवति। अतः यत्र अंगम तत्र अंगेन प्रत्ययः आक्षिप्तो भवति। अत्रापि अंग शब्देन प्रत्ययस्य आक्षेपः क्रियते प्रत्यये इति पदस्य। प्रत्यये इत्यपि सप्तम्यन्तम्, तस्य विशेषणं सि इत्यपि सप्तम्यन्तम्। विशेषणे तदन्त विधिं बाधित्वा सप्तम्यन्तस्थले तदादि विधिर्भवति, यस्मिन् विधिस्तदादा वल ग्रहणे इति वचनेन। एवं च सि इत्यस्य अर्थो जातः सादिः, तस्य विशेष्यं प्रत्यये। अतः अर्थो जातः सादौ प्रत्यये परे, सकारादौ प्रत्यये। सकारादौ प्रत्यये परे सति तासेः अस्तेश्च लोपो भवति। अस्ति अर्थात अस् धातु, अस् भूभि। अस्तेः इत्यत्र स्थिप् निर्देशः वर्तते। स्थिपा धातुः गृह्यते, एक स्थिपौ धातु निर्देशे। तासिः प्रत्ययः अस्ति, लुटि लकारे अस् धातुः वर्तते अदादिगणे। अलोन्त्यस्य इति परिभाषया अन्त्यस्य लोपो भविष्यति। तासेः अन्त्यः सकारः, अस् धातोः अन्त्यः अपि सकारः। तासेः अस्तेश्च अन्त्यस्य सकारस्य लोपो भवति सादौ सकारादौ प्रत्यये परे। अत्र तु इदं सूत्रं न प्रवर्तते, यतोहि अत्र सकारादिः प्रत्ययः परः नास्ति। तासिः अस्ति भवितास्, अग्रे प्रत्ययः अस्ति रौ, स रेफादिः अस्ति, रादिः अस्ति, सकारादिर् नास्ति। अस्य सकारादि प्रत्ययस्य उदाहरणम् आगमिष्यति मध्यम पुरुषैक वचने सिपि भवितास् सि, तत्र लोपो भवति अनेन सूत्रेण। अत्र द्वितीयं सूत्रं प्रवर्तते, तदस्ति रि च। तासस्त्योर् लोपः इति सूत्रात् लोपः इत्यपि अनुवर्तते। तासस्त्योः इति पदात् एक देशानुवृत्त्या तासेः इत्यपि अनुवर्तते। रि च रादौ प्रत्यये, प्रत्यय शब्दस्य अत्रापि अंगद्वारा आक्षेपः, तस्य विशेषणं रि इति वर्तते। तत्र तदादि विधिः, अतः अर्थो जातः रादौ प्रत्यये परे लोपो भवति। कस्य लोपो भवति? तो रादौ प्रत्यये परे अस् धातुः न लभ्यते, अतः तासेः, तास् प्रत्यय मात्रस्य तासेर् लोपो भवति रादौ प्रत्यये परे। रादौ प्रत्यये परे अस् धातुः कथं न लभ्यते? यतोहि अयम् अस् धातुः सार्वधातुक लकार विषये एव प्रयुज्यते। आर्धातुक लकार विषये अस् धातोः प्रयोगो नास्ति, यतोहि तस्य स्थाने भूः आदेशो भवति। षट्सु आर्धातुक लकारेषु भूः आदेशो भवति। लुट् लकारः अपि तासेः सत्वात् आर्धातुकः, अतः रौ रस् इति भूधातोः परो भवति, न तु असेः परो भवति रौ इति वा रस् इति वा। अतः असंभवात् अस्तेः अनुवृत्तिः अत्र न कार्या, तासेः एव अनुवृत्तिः क्रियते। तासेः सकारस्य लोपो भवति रादौ प्रत्यये परे इति रीच इति सूत्रस्य अर्थः संजातः। रादौ प्रत्यये परे प्राग्वत्, प्राग्वत् अर्थात ताशस्त्योर्लोपः इति सूत्रेण यद् विधीयते तद् अनेनापि सूत्रेण विधीयते। किं विधीयते? लोपो विधीयते। अत्र भवितास् रौ इत्यस्यां स्थितौ रादिः प्रत्ययः अस्ति रौ इति, तस्मिन् प्रत्यये परे भवितास् इत्यत्र तासेः यः अन्त्यः सकारः, तस्य सकारस्य ऋच इति सूत्रेण लोपो भवति। सकारस्य लोपे भविता रौ इति रूपं सिद्धम्। एवमेव प्रथम पुरुष बहुवचने झेः स्थाने लुटः प्रथमस्य डारौ रसः इति सूत्रेण रस इति आदेशे भवितास् रस
अत्रापि रस इति प्रत्ययः रादिः तस्मिन् प्रत्यये परे सकारस्य ऋच इति सूत्रेण लोपो भवति सकार लोपे भविता रस ऋत्वे विसर्गे भवितारः इति रूपं सिद्धम् एवं प्रथम पुरुषे त्रीणि रूपाणि जातानि भविता भवितारौ भवितारः एवमेव मध्यम पुरुषैक वचने सीपी प्रत्यये भवितास् सी इत्यत्र तासस्त्योर्लोपः इदं सूत्रम् अत्र प्रवर्तते सकारादिः प्रत्ययः वर्तते सी तस्मिन् प्रत्यये परे तासेः सकारस्य लोपो भवति सकार लोपे भविता सी भविता सी इति रूपं सिद्धम् अन्यत्र अन्येषु प्रत्ययेषु सकार लोपो नास्ति तत्र भवितास् इति शब्देन सह प्रत्ययाः योजनीयाः मध्यम पुरुष द्विवचने भवितास्थस् ऋत्वे विसर्गे भवितास्थः मध्यम पुरुष बहुवचने भवितास्थः वर्ण योजने भवितास्थः उत्तम पुरुषैक वचने भवितास्मि योजने भवितास्मि द्विवचने भवितास्वः बहुवचने भवितास्मः एवं च लुटि सर्वाणि रूपाणि भवद्भिः साधितानि भविता भवितारौ भवितारः भवितासि भवितास्थः भवितास्थः भवितास्मि भवितास्वः भवितास्मः इदानीम् अत्रैव विरामो भवतु अथवा अग्रे श्रोतुम् इष्यते विरामः भवतु अत्रैव विरामः विधीयते नमो नमः।